हरिः ॐ। सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वनारायणं देवमक्षरं परमं प्रभुं विश्वतः परमं नित्यं विश्वनारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणं परं ब्रह्म तत्त्वन्नारायणः परः नारायणपरो ज्योतिरात्मा नारायणः परः यच्च किञ्चिच्च तद्यस्ति दृश्यते स्तूयतेऽपि वा अन्तर्बहिस्ततः सर्वं व्याप्य नारायणस्थितः। अनन्तमव्ययं कविगुं समुद्रेन्द्रं विश्वशम्भुवं पद्मकोशप्रतीताशगुं हृदयं यदोमुखम् अतो निश्चावितस्यान्तु नात्यमुपरि तिष्ठति हृदयं तद्विजानीयात् विश्वस्याहतनं महत्। सन्ततगुं शिराभिस्तुलं पत्याकोशसन्निभं तस्यान्ते सुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाक्षिर्विश्वतोमुखः सोऽख्रभुक्रिभजन्ति स्वन्नाहारमधरः कविः सन्तापयति स्वं देहनाकाततलमस्तकं तस्य मध्ये वह्निशिखा अनियोतिर्व्यवस्थितः नीलतो यदमस्यस्ता विद्युल्लेखेव भास्वरः नीवारशूकमत्तन्वी पीता वा आस्यनुपमा तस्याशिका मध्ये परमात्मा व्यवस्थितः स ब्रह्मः स शिवस्येन्द्रः सूक्ष्मरः परमस्वरात् ऋतगुं सत्यं परं ब्रह्म पुरुषं ऊर्ध्वरेतं विरूपाक्षं विश्वरूपाय वै नमः। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। हरिः ॐ।